नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समृद्धतः एकोनसप्ततितम श्लोकः अहमत्र पठामि। विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। अतः श्लोकस्य पदच्छेदः विहाय कामान् यः सर्वान् पुमान् चरति निःस्पृहः निर्ममः निरहङ्कारः सः शान्तिम् अधिगच्छति। अनन्तरं श्लोकस्य अन्वयः यः पुमान् सर्वान् कामान् विहाय निःस्पृहः निर्ममः निरहङ्कारः चरति सः शान्तिम् अधिगच्छति। अतः परं श्लोकस्य सारांशश्च भवन्तः शृण्वन्तु। यः पुमान् समस्तकामान् इच्छांश्च परित्यज्य आशा ममता अहङ्काररहितश्च वर्तते सः शान्तिम् अवाप्नोति इति श्लोकस्य सारांशः। धन्यवादः।